यस्य नास्ति स्वयं प्रज्ञा शास्त्रं तस्य करोति किम्। लोचनाभ्यां विहीनस्य दर्पणः किं करिष्यति। विना वेदं विना गीतां विना रामायणीं कथां विना कविं कालिदासं भारतं नहि। उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः। न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। जानाति विविधा भाषाः जानाति विविधा कलाः आत्मानं नैव जानाति यो न जानाति संस्कृतम्। प्रथमेनार्जिता विद्या द्वितीयेनार्जितं धनं तृतीयेनार्जितं पुण्यं चतुर्थे किं करिष्यति। गंगा सरस्वती सिन्धुर् ब्रह्मपुत्रश्च गण्डकी कावेरी यमुना रेवा कृष्णा गोदा महानदी।